यनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। श्रौत्रारन्ति च नैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्। कृदन्तप्रकरणे वयं सम्प्रति भवामः। तत्र अग्रिमसूत्रं वर्तते देवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्त्र चित्र क्षेत्र संख्या जंघा बाह्वहर्य तद्धनुररुषु इति एकपदम् इदं सूत्रं दिवा च विभा च निशा च प्रभा च भाश्च कारश्च अन्तश्च अनन्तश्च आदिश्च बहुश्च नान्दी च किं च लिपिश्च लिबिश्च बलिश्च भक्तिश्च कर्ता च चित्रञ्च क्षेत्रञ्च संख्या च जंघा च बहुश्च अहश्च यच्च तच्च धनुश्च अरुश्च इति एतेषां सप्तविंशति शब्दानाम् इतरेतरयोगद्वन्द्वात् सप्तमी विभक्ति बहुवचनं हर्यत्तद्धनुररुषु इति क्रन्यो हेतु ताच्छिल्यानुलोम्येषु इति सूत्रात् क्रन्यः इति अनुवर्तते। चरेष्टः इति सूत्रात् टः इति अनुवर्तते। क्रन्यो हेतु ताच्छिल्यानुलोम्येषु इति सूत्रात् हेतु ताच्छिल्यानुलोम्येषु इत्यपि अनुवर्तते। धातोः इति अधिकृतम्। एवञ्च अस्य सूत्रस्य अर्थः येषु उपपदेषु, यतोहि हर्यत्तद्धनुरुषु इति बहुवचनमस्ति, तत्र सप्तमी बहुवचनमस्ति, सप्तमी विभक्तिः अस्ति, अतः तत्रोपपदं सप्तमीस्थम् इति परिभाषा अत्र उपतिष्ठति। येषु उपपदेषु येषु उपपदभूतेषु कृञः टस् स्यात् अहेत्वादावपि अपि न हेत्वादौ अपि। एकैकम् उदाहरणं पश्यामः। दिवाकरः आदौ अस्ति दिवाशब्दः। दिवाकरः इति दिवा इति आदन्तम् इदम् अव्ययम् अह्नि इत्यस्मिन् अर्थे वर्तते। दिवा इति अधिकरणशक्तिप्रधानम् अव्ययमस्ति। अतः अधिकरणशक्तिप्रधानस्य दिवा इति शब्दस्य वृत्तिविषये कर्मत्वं वक्तव्यम्। दिवा इत्युक्ते अहनि इत्यर्थः। दिवा अहनि अर्थात् प्राणिनः चेष्टायुक्तान् करोति। प्राणिनः चेष्टायुक्तान् करोति इति विग्रहः। दिवा कृ ट दिवाकरः इति दिवाकरः। एवं विभाकरः दिवा विभां करोति इति विभाकरः। दिवाकरः इत्यत्र प्रक्रियां कथयामि, अन्यत्र तथैव प्रक्रिया वक्तव्या। दिवा नस् कृ ट उपपदमति सुपो धातु प्रातिपदिकयोः दिवा कृ ट अनुबन्धलोपे दिवा कृ अ सार्वधातुक अर्धधातुकयोः इति गुणः दिवाकर अ दिवाकर कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ विसर्गे पुल्लिङ्गे दिवाकरः, स्त्रीलिङ्गे दिवाकरी। एवं विभां करोति इति विभाकरः। एवं निशां करोति इति निशाकरः। एवं भास्करः भाः करोति भासं करोति इति भाः भासो भासः भासं करोति इति भास्करः। भास्करः इत्यत्र भाः करोति इति विग्रहे अत्र अतः क्रकमि कंस इत्यत्र अत इति तपरकरणात् सत्वं न प्राप्नोति। सत्वे अप्राप्ते कुप्वः कप्वो च इति जिह्वामूलीय
विसर्गौ प्राप्नुतः। अतः अयं शब्दः कस्कादिषु पठितः इति कृत्वा कस्कादिपाठात् जिह्वामूलीयः विसर्गो वा न भवति, किन्तु विसर्गः भवति, तदानीं भास्करः इति भवति। एवं बहुकरः, अयं बहुकरः इत्यत्र संख्या बहुगण उतुडति संख्या इति सूत्रेण संख्या संज्ञा विधीयते बहुशब्दस्य। अतः दिवाविभा इत्यादि सूत्रे संख्या इति एकत्र वर्तते। संख्या इत्यनेन एकद्व्यादीनां ग्रहणे बहुशब्दस्यापि ग्रहणे सिद्धे पुनः अत्र बहुशब्दस्य ग्रहणं किमर्थम् इति सन्देहः। तत्र उच्यते बहुशब्दस्य वैपुल्यार्थं संख्यापेक्षया पृथक् ग्रहणमिति। अत्र यः बहुशब्दः वर्तते वैपुल्यावाची बहुशब्दः, अतः वैपुल्यवाचिनः बहुशब्दस्य ग्रहणात् बहु इत्यनेन संख्यावाचकः न स्वीक्रियते। संख्यावाचक बहुशब्दस्तु अग्रे संख्या इत्यनेन गृह्यते। प्रकृते किं जातं? बहुकरः इति रूपं सिद्ध्यते। नाम वैपुल्यं करोति, बहु करोति, बहुं करोति इति वा। पुल्लिङ्गे बहु, नपुंसकलिङ्गे बहु करोति, बहुकरः। लिपि लिपि शब्दौ पर्यायौ, लिपिं करोति लिपिकरः, लिपिं करोति इति लिपिकरः। संख्या एककरः, एकं करोति इति एककरः, द्वौ करोति इति द्वौ कुरुतः इति द्विकरः, त्रिकरः इति। अहस्करः, अहः करोति इति अहस्करः। अत्र कस्कादिषु अहः शब्दस्य पाठात् सत्वम्। एवं धनुष्करः, धनुः करोति, धनुष्करः। नित्यं समासे अनुत्तरपदस्थस्य इति अत्र षत्वं, न तु इदुदुपदस्य चाप्रत्ययस्य इत्यनेन षत्वं। धनुष्करः। एवमेव अरुष्करः इति। अग्रे एकं वार्तिकमस्ति, किं यत्तद् बहुषु क्रयोः अज् विधानम् इति। अत्र सूत्रे किं लिपि लिपि बलि किम् इति शब्दः वर्तते। अतः किं यत्तद् बहुषु क्रयः अद्विधानम् इति वार्तिकम् आरब्धम्। किङ्करा, किं करोति इति किङ्करा। अत्र किङ्करा इत्यत्र अच् प्रत्ययः भवति अनेन वार्तिकेन। किं यत्तत् बहुषु क्रयः अज् विधानम्। किं कृ अच्, किङ्कर् अच्, किङ्करा। ट चेत् टिड्ढाणे, टित्वात् टिड्ढाणे इत्यनेन ङि प्राप्नोति स्म। अच् इति कृत्वा अजातदष्टाप् इत्यनेन अत्र टाप् प्रत्ययः एव भवति। किङ्करा। एवं यत्करा, यं करोति इति यत्करा। एवं तं करोति इति तत्करा। हेत्वादौ टं बाधित्वा परत्वादच्। यद्यपि किं करोति इति विग्रहे क्रयो हेतु ताच्छिल्यानुलोम्येषु इत्यनेन ट प्रत्ययः प्राप्तः। किं यत्तद् बहुषु क्रयो अज्विधानम् इति वार्तिकेन अच् प्रत्ययः प्राप्तः। हेत्वादौ टं प्रत्ययः प्राप्तः। टं प्रत्यये प्राप्ते परत्वात् अनेन अच् प्रत्ययः विधीयते। किङ्करी इत्यत्र उच्यते। किङ्करी इत्यत्र किं करोति इति विग्रहे क्रयो हेतु इत्यनेन ट प्रत्ययः, अनेन किं भवति? अच्, अतः किङ्करा इत्येव। तर्हि किङ्करी इति शब्दः वर्तते कथम् इति चेत् अत्र प्राचीनाः वैयाकरणाः कथयन्ति, विप्रतिषेधे परं, परशब्दः इष्टवाचि, तत् यदि पूर्वमिष्टं तर्हि विप्रतिषेधे परं नाम पूर्वं कार्यम् इत्यनेन ट प्रत्ययः एव भवितुम् अर्हति। अतः ट प्रत्ययः प्राप्नोति तेषां मते किङ्करीति। किन्तु दीक्षितः कथयति अत्र विप्रतिषेधे परम् इत्यनेन परकार्यम् अच्चैव भवति। किङ्करी इति रूपं तु साधनीयं खलु, तत्तु किङ्करस्य स्त्री इति विग्रहे पुंयोगादाख्यायाम् इत्यनेन ङेषि किङ्करी इति रूपं सिद्ध्यति इति। एवं
उदाहरणानि अस्य सूत्रस्य अस्माभिः दृष्टानि यत्र विशेषाः सन्ति तत्र विशेषतया अस्माभिः किञ्चित् उक्तम् अन्यानि यानि उदाहरणानि नोक्तानि तानि उक्त उदाहरणवत् द्रष्टव्यानि सन्ति अग्रे गच्छामः कर्मणि भृतौ इति सूत्रम् कर्मणि कर्मन् इति शब्दस्य सप्तमी विभक्ति एकवचनं भृतौ भृति इति शब्दस्य सप्तमी विभक्ति एकवचनं भृतिः नाम यः वेतनादिना वेतनं स्वीकृत्य धनं स्वीकृत्य परार्थं कार्यं करोति सः भृतिः इति उच्यते यद्यपि कर्मण्यण इति सूत्रात् कर्मणि इति सप्तम्यन्तं पदम् अनुवर्तते एवम् अनुवृत्ते पुनः अत्र कर्मणि इति पदं किमर्थम् इति चेत् अत्र कर्मणि इति शब्दः कर्मन् इति आनुपूर्वी यः शब्दः वर्तते तत्परः वर्तते शब्दपरः वर्तते अतः कर्मशब्दे उपपदे कर्मणि इति सप्तमी कर्मशब्द तत्र उपपदं सप्तमे स्थं कर्मशब्दे उपपदे क्रञो हेतुताच्छिल्यानुलोम्येषु इति सूत्रात् क्रञः इति अनुवर्तते चरेष्टः इति सूत्रात् टः इति अनुवर्तते कर्मशब्दे उपपदे कर्मणि करोतेः टस्यात् इति सूत्रार्थः कर्म करोति कर्मकरः इति उदाहरणं पश्यतु कर्म करोति इत्यत्र कर्मन् इति शब्दः कर्मणि वर्तते नाम द्वितीया विभक्तौ वर्तते कर्म करोति अत्र सूत्रे कर्मणि भृतौ इति सूत्रे कर्मणि इति उक्तत्वात् आनुपूर्वी शब्दस्य ग्रहणमिति उक्तं तदपि अत्र अस्ति कर्म करोति इति एवं कर्मन् ङस् कृ ट उपपदमति सुपो धातु इति सुब्लुक् नलोपः प्रातिपदिकान्तस्य कर्म कृ आ अयं ट अर्धधातुकः अतः सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः भवति कर् कर्म कर् आ कर्मकर कर्मकरः भृतकः यः वेतनादिना नाम धनं स्वीकृत्य परार्थं कार्यं करोति सः भृतकः इति उच्यते तादृशभृतके गम्यमाने भृतौ भृतिः नाम भृतकः भृतके गम्यमाने कर्मशब्दे कर्मणि उपपदे कृधातुः ट प्रत्यये कर्मकरः भृतकः कर्मकरः इति रूपं सिद्ध्यते यदि वेतनादिना वेतनं स्वीकृत्य कर्म न करोति एवमेव सामान्यतया कर्म करोति तदानीं भृतिः तत्र नावगम्यते इति कृत्वा तत्र तु कर्मण्युपपदे कर्मशब्दे उपपदे कृधातुः अणेम कर्म करोति इति कर्मकारः अन्यः नाम भृतकात् अन्यः अग्रे त प्रत्यय निषेधविधायकं सूत्रम् आरभ्यते न शब्दश्लोक कलह गाथा वैर चाटु सूत्र मंत्रपदेषु इति न शब्दश्लोक कलह गाथा वैर चाटु सूत्र मंत्रपदेषु इति पदच्छेदः द्विपदं सूत्रम् न इति निषेधार्थकम् अव्ययम् शब्दश्लोक कलह गाथा वैर चाटु सूत्र मंत्रपदेषु इति सप्तमे विभक्ति बहुवचनं शब्दश्च श्लोकश्च कलहश्च गाथा च वैरश्च चाटुश्च सूत्रञ्च मन्त्रश्च पदञ्च इति अष्टौ शब्दाः अत्र सन्ति एतेषाम् इतरेतरयोगद्वन्द्वः शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदानि 9 शब्दाः सन्ति तेषु शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु एतेषु उपपदेषु सप्तमी खलु अतः तत्र उपपदं सप्तमी स्थम् एतेषु उपपदभूतेषु क्रञो हेतु ताच्छिल्यानुलोम्येषु इति सूत्रात् क्रञः इति अनुवर्तते चरेष्टः इति सूत्रात् टः इति अनुवर्तते न इति अत्रैव सूत्रे पठितम् येषु उपपदभूतेषु क्रञः तो न स्यात् इति सूत्रार्थः नाम क्रञो हेतु ताच्छिल्यानुलोम्येषु इति सूत्रेण
कृ धातोः यः ट प्रत्ययः प्राप्तः आसीत् सः हेत्वादिषु प्राप्तः ट प्रत्ययः अनेन प्रतिषिध्यते। शब्दकारः इति शब्दं करोति इति विग्रहे शब्दं करोति हेतुः तच्छीलः तद् अनुलोमः त्रिषु कश्चन अर्थः अत्र अस्ति। शब्दं करोति इति विग्रहे क्रञो हेतु इत्यनेन ट प्रत्ययः प्राप्तः। शब्द इति उपपदे कृ धातुः ट प्रत्ययः निषिध्यते इति अनेन सूत्रेण उच्यते। ट प्रत्यय निषेधे कर्मण्यण इति सूत्रेण अण् प्रत्ययः भवति। कृ अण् इदानीम् अयं नित् नित्वात् अचोञ्णिति इत्यनेन वृद्धिः कार अकार शब्दकारः शब्दाङ्गस् कृ अण् उपपदमति सुपो धातु प्रातिपदिकयोः अचोञ्णिति शब्द कृ नित्तयम् अण् अचोञ्णिति निति निति च प्रत्यये परे अजन्तस्य अङ्गस्य वृद्धिः स्यात् कार आकार शब्दकारः शब्दकारी टिड्डाणे ङेट् स्त्रीलिङ्गे शब्दकारः श्लोककारः कलहकारः गाथाकारः वैरकारः चाटुकारः सूत्रकारः पाणिनिः सूत्रकारः शङ्कराचार्यः सूत्रकारः बादरायणः सूत्रकारः मंत्रकारः पदकारः इति। अग्रे स्तंभशकृतोरिन् इति सूत्रम्। स्तंभशकृतोः इन् इति पदच्छेदः द्विपदम् इदं सूत्रम्। स्तंभशकृतोः इति सप्तमे विभक्ति द्विवचनम् इन् इति प्रथमा विभक्ति एकवचनं विधीयमानं धातोः इति अधिक्रियते। क्रञो हेतु ताच्छील्यानुलोम्येषु इति सूत्रात् क्रञः इति पञ्चम्यन्तं पदम् अनुवर्तते। स्तंभशकृतोः कर्मणोः उपपदयोः कृञः इन् प्रत्ययः स्यात् कर्तरि इति अस्य सूत्रस्य अर्थः फलति। व्रीहिवत्सयोरिति वक्तव्यम् इति एकं वार्तिकमस्ति। नाम स्तम्भे उपपदे कृ धातोः व्रीहौ गम्यमाने इनि प्रत्ययः एवं शकृत् इति कर्मणि उपपदे वत्से गम्यमाने क्रञः इन् प्रत्ययः स्यात् इत्यर्थः। स्तंभं करोति इति विग्रहे स्तंभ इति उपपदे कृ धातोः इनि प्रत्ययः स्तंभ नस् कृ इन् नकारस्य हलन्त्यम् इति अवशिष्यते। इ इति न शित् नापि तिङ् अतः शेषपुटौ प्रविष्टः अतः अर्धधातुकं शेषः इति सूत्रेण अर्धधातुकसंज्ञा। इगन्तमङ्गमस्ति कृ इति सार्वधातुक अर्धधातुकयोः इत्यनेन तस्य गुणः। स्तम्भ उपपदमतिं सुपोधातुक प्रातिपदिकयोः स्तम्भ कर् इ स्तम्भकरी स्तम्भकरिः व्रीहिः इति स्तम्भकरिः व्रीहिः स्तम्भं तृणनिचयं करोति इति तस्य अर्थः। एवमेव शकृत्करिं करिः वत्सः शकृत् करोति इति शकृत्करः वत्सः इति। व्रीहिवत्सयोः किं स्तम्भकारः शकृत्कारः स्तम्भं करोति स्तम्भकारः अत्र तु व्रीहिवत्सयोः अर्थयोः नास्ति। व्रीहिः स्तम्भं करोति व्रीहिः इति नास्ति एवं शकृत् करोति वत्सः इति न। अतः अत्र इन् प्रत्ययः न भवति किन्तु कर्मण्यण इत्यनेन अण् प्रत्यये स्तम्भकारः शकृत्कारः इत्येव भवति। अग्रे सूत्रं हरतेः धृतिनाथयोः पशौ
इति। हरतेः धृतिनाथयोः पशौ इति पदच्छेदः त्रिपदं सूत्रम्। हरतेः इति ह्रै हरणे इति धातोः पञ्चमी विभक्ति एकवचनं। हृ इति धातोः इक्ष्तिपो धातुनिर्देशे इति सूत्रेण वार्तिकेन स्तिपानिर्देशः क्रियते। धृतिश्च नाथश्च धृतिनाथौ तयोः धृतिनाथयोः इति। सप्तमी विभक्ति द्विवचनम् इतरेतर योगद्वन्द्वः। पशौ पशु शब्दस्य सप्तमी विभक्ति एकवचनं। कः अर्थः? अत्र स्तम्भशकृतोरिन् इति सूत्रात् इन् इति अनुवर्तते। कर्तरि अयं प्रत्ययः। तत्रोपोदम् इति परिभाषा उपतिष्ठते। धृतिनाथयोः इति सप्तमी अस्ति अतः। सूत्रार्थः धृतिनाथयोः उपपदयोः। धृतिनाथयोः उपपदयोः हृञः ह्रै हरणे इति धातोः इन् स्यात्। इन् प्रत्ययः भवति। पशौ कर्तरि पशौ गम्यमाने कर्तरि इति। धृतिः इत्युक्ते चर्मभस्त्रिका इति उच्यते। चर्मभस्त्रिका। नाथ शब्दस्य विवरणम् अग्रे दीयते। नाथं नासारज्जुं नासारज्जुः नासिका प्रोत रज्जु रज्जुः इत्यर्थः। नाथ इत्यस्य भवतु। धृतिं हरति नाम चर्मभस्त्रिकां हरति इति धृतिहरिः। धृतिं हरति। धृति ङस् ह्रै हरणे हृ इन् उपपदमति सुपो धातु इति सुब्लुक्। धृति हृ इन् इत्यत्र नकारस्य हलन्त्यं। धृति हृ इ सार्वधातुक इति गुणः। इ प्रत्ययः अर्धधातुकः। इगन्तम् अङ्गमस्ति हृ इति। अतः सार्वधातुक अर्धधातुकयोः इगन्तस्य अङ्गस्य गुणः स्यात् सार्वधातुके अर्धधातुके च परे। धृति हर् इ धृतिहरि कृदन्तत्वात् प्रातिपदिकसंज्ञायां समुत्पत्तौ रुत्वे विसर्गे धृतिहरिः। एवं नाथं नाम नासारज्जुं हरति इति नाथहरिः। पशौ किं? धृतिहारः नाथहारः नाम धृतिहरिः श्वा नाथहरिः गौः। गोः खलु तत् रज्जुबन्धनमेवं नासिकायां क्रियते। अन्यत्र कुत्रचित् रज्जुबन्धनं क्रियते चेत् हरति चेत् तत्र तु ऐ न भवति। पशावेव ऐ भवति। नाथहारः तत्र अणेम् अतः अचोञ्यणित् इति वृद्धौ नाथहारः धृतिहारः इति। अग्रे सूत्रं फले गृहिरात्मंभरिश्च। फले गृहिरात्मंभरिः च इति पदच्छेदः द्विपदं सूत्रम्। फले गृहिश्च आत्मंभरिश्च। फले गृहिः आत्मंभरिः च इति पदच्छेदः त्रिपदं सूत्रम्। फले गृहिः आत्मंभरिः च इति। अत्र फलानि गृह्णाति इति विग्रहे फल इति कर्म उपपदे गृह इति धातोः इनि प्रत्ययः भवति। उपपदस्य एदन्तत्वम् एवं गृहधातोः इन् प्रत्ययश्च निपात्यते। पुनरेकवारं कथयामि। फल इति कर्म उपपदे गृहधातोः इन् प्रत्ययः एवं उपपदस्य फल इति लकारोत्तरवर्ति अकारस्य एदन्तत्वं निपात्यते।
फलानि गृह्णाति इति फले ग्रहिः। फल नस् ग्रह इन् उपपदमतिं सुपोधातो फल ग्रह इ एदन्तत्वं निपात्यते अनेनैव सूत्रेण फले ग्रही फले ग्रहिः। उपपदस्य एदन्तत्वं ग्रहेः इन् प्रत्ययश्च निपात्यते। आत्मानं बिभर्ति इति आत्मं भरिः। आत्मानं बिभर्ति डुभ्रै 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 धारणपोषणयोः इति धातुः जुहोत्यादिगणे पठितः। आत्मन् ङस् भृ इन् उपपदमतिं सुबोधात् प्रातिपदिकयोः आत्मन् भृ इन् इ इदानीं नलोपः प्रातिपदिकान्तस्य इति नलोपे कृते आत्मनः मुमागमः निपात्यते। आत्मा इति शब्दस्य मुम् मित् मित्वात् अन्त्यादचः परः भवति। आत्मम् इति जातम्। आत्मं भृ इ अयम् अर्धधातुकः इगन्तमङ्गमस्ति अतः सार्वधातुकार्धधातुकयोः इति गुणः भरि आत्मं भरि। मकारस्य मोनुस्वारः इत्यनेन अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः अथवा वापनान्तस्य विकल्पेन आत्मं भरिः भ्रञः इन्। अत्र आत्मन् इति नलोपे कृतेव मुमागमः भवति। फले ग्रहिरात्मं भरिश्च इति सूत्रे चकारः अनुक्तसमुच्चयार्थकः इति उच्यते। अत्र सूत्रे कश्चन शब्दः न उक्तश्चेत् प्रयोगे अत्र सः शब्दः पठ्यते स्म चेत् यादृशं रूपं भवति स्म तादृशं रूपम् इदानीं चकारात् वक्तव्यः इति। तेन कुक्षिं भरिः इति रूपं साध्यते। कुक्षिं बिभर्ति इति कुक्षिं भरिः अत्रापि मुमागमः निपात्यते। चान्द्रास्तु चान्द्र नाम सोऽपि कश्चन वैयाकरणः नाम चान्द्रवैयाकरणाः पठयन्ति चान्द्रमते चान्द्रमतं ये अनुसरन्ति ते चान्द्राः आत्मोदरकुक्षिषु इति पेठुः। आत्म उदरकुक्षिषु येषु उपपदेषु किं भवति बृहदातोः मुमागमः बृहदातोः इनि प्रत्यये उपपदस्य मुमागमः भवति। आत्मं भरिः उदरं भरिः कुक्षिं भरिः इति। ज्योत्सनाकरम्भम् उदरं भरयश्चकोराः। ज्योत्सनाकरम्भम् उदरं भरयः चकोराः इति मुरारिः कश्चन कविः लिखति। तत्र उदरं भरयश्चकोराः उदरं भरयः इति। अतः चकारः अनुक्तसमुच्चयार्थः इति अस्माभिः उक्तम्। अनुक्तसमुच्चयार्थत्वात् उदरं भरयः इत्यपि रूपं सिद्ध्यति। उदर इति उपपदे बृहदातोः इनि प्रत्यये मुमागमः उदरं भरयः। चान्द्राः आत्मोदरकुक्षिषु इति उक्त्वा एतेषु उपपदेषु बृहदातोः इनि प्रत्यये उपपदभूतस्य मुमागमः भवति इति कथयन्ति भवतु। अग्रे एजेः खष् एजेः खष् इति सूत्रम्। एजेः खष् इति पदच्छेदः द्विपदं सूत्रम्। एजेः इति अयम् एज्र कम्पन इति धातोः इक्ष्तिपो धातुनिर्देशे इत्यनेन इकानिर्देशः न किन्तु एज्र कम्पन इति धातोः निचानिर्देशः। तस्य पञ्चमी विभक्ति एकवचनं निजन्तस्य एजेः इति। अतः नि एजे इत्यत्र नि प्रत्ययः अस्ति। प्रत्ययग्रहणपरिभाषया तदन्तं गृह्यते ण्यन्तात् इति। ण्यन्तात् एजेः खष् स्यात् कर्मणि उपपदे। किमस्ति जनम्
अथवा जनान् एजयति, एज्ड् कम्पनी इति धातोः एजयति इति रूपं। जनम् एजयति इति विग्रहे जन इति उपपदे जन नस् एज् धातोः णिचि एजि इति भवति। जन नस् एजि इति स्थिते एजेः खश् इति सूत्रेण खश् प्रत्ययः विधीयते। जन नस् एजि खश्। खश् इत्यत्र शकारस्य हलन्त्यं खकारस्य लशक्वतदित अ इति अवशिष्यते। अयं षित् अपि च खित्। शु इत्यस्य सह षित् अयम् अकारः षित्। ख इत्यस्य सह खित् अयम् अकारः खित् अपि। प्रयोजनं किमिति अचिराद् वक्ष्यते। अयं षित् अतः षित्वात् तिङ्क्षित् सार्वधातुकम् इति सूत्रेण तस्य अ इत्यस्य सार्वधातुकसंज्ञा भवति। अयम् एजि इति ण्यन्तः धातुः, अतः प्रत्ययः षित् इति कृत्वा कर्तरि शप् कर्तर्थे अयं खश् कर्तरि विहितः, कर्तप्रत्ययः कर्तरि अयं विहितः। कर्तरि शप् कर्तर्थे सार्वधातुके परे धातोः शिप् स्यात्। खश् षित् कर्तरि सार्वधातुकः सः षित्वात् कर्तृत्वे सार्वधातुके परे एजि इति धातोः शप् इति प्रत्ययः। कारस्य हलन्त्यं शकारस्य लशकुतदिते अ इति अवशिष्यते। एजि अ अ जन ङस् एजि अ अ। इदानीं शप् अकारः मध्ये यः वर्तते सः षित्, अतः तस्य सार्वधातुकसंज्ञा इगन्तम् अङ्गमस्ति एजि इति। अतः सार्वधातुकार्धधातुकयोः इत्यनेन गुणः एजे जन ङस् एजे अ अ। एचोयवायावः इति अयादेशः। जन ङस् एजै अ अ। जन ङस् एजय अ। उपपदमतिं सुपोधातु प्रातिपदिकयोः जन एजय इति अस्ति। अत्र पश्यतु जन एजय इति स्थिते इदानीम् एकं सूत्रम् आरभ्यते अरुर्द्विषदजन्तस्य मुम् इति। जन इति शब्दस्य मुमागमः वक्तव्यः, तदर्थम् इदं सूत्रम् आरब्धम्। अरुर्द्विषदजन्तस्य मुम् इति। अरुश्च द्विषच्च अच्छ अन्ते यस्य सः अजन्तः अजन्तश्च। अरुर्द्विषदजन्तं समाहारद्वन्द्वः। अरुश्च द्विषच्च अजन्तश्च अरुर्द्विषदजन्तं तस्य अरुर्द्विषदजन्तस्य मुम्। अरुर्द्विषदजन्तस्य षष्ठी विभक्ति एकवचनं, मुम् इति विधीयमानं प्रथमा विभक्ति एकवचनं। खित्यनव्ययस्य इति सूत्रात् खिति इति अनुवर्तते। अलु उत्तरपदे इति सूत्रात् उत्तरपदे इति अनुवर्तते। खिति इति उत्तरपदे इत्यस्य विशेषणं विशेषणत्वात् तदन्तविधि खिदन्ते उत्तरपदे इति। खित्यनव्ययस्य इति सूत्रात् अनव्ययस्य इत्यपि अनुवर्तते। एवञ्च अरुर्द्विषदजन्तस्य मुम् इति सूत्रस्य अर्थः इत्थं फलति। अरुषः द्विषतः अजन्तस्य मुमागमः स्यात् खिदन्ते उत्तरपदे न तु अव्ययस्य इति। अत्र पश्यतु जन एजय एजय इति उत्तरपदम्। उत्तरपदं नाम समासस्य चरमावयवे रूढम् इति सामान्यतया अर्थः। एजय इति खिदन्तं खश् प्रत्ययान्तम् उत्तरपदमस्ति। अतः अजन्तस्य जन इति अजन्तः शब्दः पूर्वपदम् अजन्तं वर्तते, तस्य मुम् इति आगमः। मुम् मकारस्य हलन्त्यं मु इति उकारः अनुनासिकः उपदेशयोनासिकः इत्यनेन संज्ञा तस्य लोपः मु इति अवशिष्यते। अतः मित्वात् जन इति अन्ते यः च् वर्तते तस्य अन्तावयवः भवति। अन्तावयवे मुमागमे अन्तावयवे जनम् एजय जनमेजय कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुबुत्पत्तौ जनमेजय जयः सुबुत्पत्तौ ऋत्वे विसर्गे जनमेजयः।
अरुद्विषदजन्तस्य मु अरुषो द्विषतो अजन्तस्य मुमागमः स्यात् खिदन्ते उत्तरपदे न तु अव्ययस्य शित्वात् शबादि पूर्वं पाठितं जनम् एजयते इति जनमेजयः वातशुनीति वातशुनीतिल शर्तेषु अजधेट् तुद जहातिभ्यः खश उपसंख्यानम् केवलम् एजेः खश इत्येव न वातशुनि तिल शर्धेषु एतेषु उपपदेषु वात इति शब्दे उपपदे एवं शुनि इति शब्दे उपपदे तिल इति शब्दे उपपदे शर्ध इति शब्दे उपपदे अज धातोः धेट् धातोः तुद धातोः जह नाम जह नाम वहाक्त्यागे इति धातोः किं भवति खश् प्रत्ययः भवति इति वक्तव्यं यथासङ्ख्यमन्वयः वातशब्दे उपपदे अज धातुः एवं शुनि शब्दे उपपदे धेट् धातोः खश् एवं तिल इति शब्दे उपपदे तुद धातुः खश् एवं लश इति शब्दे उपपदे एवं वात शुनि तिल शर्ध चत्वारः अज धेट् तुद एवं वात शब्दे उपपदे अज धातोः खश् शुनि शब्दे उपपदे धेट् धातोः खश् तिल शब्दे उपपदे तुद धातोः खश् एवं शर्ध शब्दे उपपदे ओहाक् धातोः खश् प्रत्ययः भवति इति वक्तव्यम् वातमजा मृगाः वातम् अजन्ति वातम् अजन्ति इति वातमजाः वातमजन्ति इति वातमजाः मृगाः वात नस् अजगतो खश् वात नस् अज खश् खश् हलन्त्यं दशकुतदिते इति अवशेषित एं सित् शित् अतः सार्वधातुकः अतः कर्तरि शप् कर्तृत्वे सार्वधातुके धातुः शप् स्यात् वात अज अ वात अज वात अज अतो गुणेति पररूपम् इदानीम् अजन्तः अजन्तं पूर्वपदमस्ति वात इति अतः अरुर्द्विषदजन्तस्य मुम् इत्यनेन उमागमः वातमजाः मृगाः इति एवं शुनिन्धयः इति अग्रिमकक्षायां पठामः श्रोत्रारन्ते च निर्गुण्यैर्महर्षिविदः दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजेतेतराम्